अथ देवी माहात्म्यम् अथ देव्याः कवचम् ओम् अस्य श्रीचण्डे कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजम् दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणाम् यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकम् देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निनादह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् केटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थं देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्री आज्ञेयामग्निदेवता दक्षिणेवतु वाराही नैरृत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी उदेच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेद् अधस्ताद्वैष्णवी तथा एवं दश दिशो रक्षेच्छामुण्डा शववाहना
जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखा मुद्योदिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्किनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्धयोः खड्गिणी रक्षेद्बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद्गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं हृदे महिषवाहिनी कट्यां भगवती रक्षेज्जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्पयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलेषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कपे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां क्षत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानं उदानं च समानकम् वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराये धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकन्न गच्छेत्तु यदीच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः
यम यम चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रम् अपमृत्युमिवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः सगजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डागिन्यश्च महाबलाः ग्रहभूतपिशाशाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननम् तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते इति देव्याः कवचं सम्पूर्णम्। अथार्गळास्तोत्रम्। ॐ अस्य श्री अर्गळास्तोत्रमन्त्रस्य विष्णुर्षिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते जय त्वं देवि चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवि कालरात्रि नमोऽस्तु ते मधुकैटभ विद्रावि विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशी भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि
नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। चण्डिके सततं ये त्वाम् अर्चयन्तीह भक्तितः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि। विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि द्विषो जहि। विधेहि देवि कल्याणं विधेहि परमां श्रियम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि। सुरासुरशिरो रत्न निघृष्टचरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि। प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि। हिमाचलसुतानाथ संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। इन्द्राणीपति सद्भाव पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवि प्रचण्ड दोर्दण्ड दैत्य दर्प विनाशिनि। रूपं देहि जयं देहि यशो देहि द्विषो जहि। देवि भक्त जनोद्दाम दत्तानन्दोदयेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि। पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं। तारिणीं दुर्गसंसारसागरस्य कुलोद्भवा। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः। स तु सप्तशती सङ्ख्या वरमाप्नोति सम्पदा। इति देव्यार्गला स्तोत्रं सम्पूर्णम्। अथ कीलकम् अथ कीलकस्तोत्रम्। ओम् अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विजानीयान्मन्त्राणामभिकीलकम्। सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः। सिद्धन्द्युच्चाटनादीनि वस्तूनि सकलान्यपि। एतेन स्तुवतां देवी स्तोत्रमात्रेण सिध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते। विना जाप्येन सिध्येत सर्वमुच्चाटनादिकम्।
समग्राण्यपि सिध्यन्ति लोकशङ्काभिमामहरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वैचण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य ताम्यथावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलां विधायैनां नित्यं जपति संस्फुटम् ससिद्धः सगणस्योऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापीह जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वानो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् क्षणेस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्छकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुघाणिः परो मोक्षस्तूयते सा न किं जनैः इति देव्याः कीलकस्तोत्रं सम्पूर्णम्। वेदोक्तं रात्रिसूक्तम् रात्रीत्याद्यष्टर्चस्य सूक्तस्य कुशिकः सौभरो रात्रिर्वा भरद्वाजो ऋषिः रात्रिर्देवता गायत्री छन्दः देवी माहात्म्यपाठे विनियोगः। ॐ रात्रि व्यख्यदायते पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियो ओधिता पूर्वप्र अमर्त्या निवतो देव्यो उद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसं देव्या यति अपेदुहासते तमाः सा नो अद्ययस्या वयन्नितेजा मन्न वीक्ष्महि वृक्षेण वासतिं वयः निग्रामासो अवीक्षत निपद्वन्तो निपक्षिणः निश्येनाशश्च दर्थिनः यावया वृक्या अमृकम् यवयस्ते नमो उर्म्ये अथ अनसुतरा अभव उपमापे शक्तिमः कृष्णम् व्यक्तमस्थिता उषऋणेव यातया उपादेगा इवाकारम् वृणीष्व दूहितर्दिवः रात्रिस्तो मन्न जिग्युषे। अथ सप्तशतीन्यासः प्रथममध्यमोत्तरचरित्राणाम् ब्रह्मविष्णुरुद्रारिषयः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः गायत्री उष्णिगनुष्टुभश्चन्दांसि नन्दाशाकम्भरी भीमाशक्तयः रक्तदन्दिका दुर्गा भ्रामर्यो बीजानि अग्निवायुः सूर्यास्तत्त्वानि ऋग्यजुः सामवेदाध्यानानि सकलकामना सिद्धये श्रीमहाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थे जपे विनियोगः। ॐ खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा
शङ्किनी चापि नीबानभुषुण्ढी परिगायुधा अङ्गुष्ठाभ्याम् नमः। ॐ शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके गण्डास्वनेन नः पाहि चापज्यानिस्वनेन च तर्जनीभ्याम् नमः। ॐ प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरी मध्यमाभ्याम् नमः। ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् अनामिकाभ्याम् नमः। ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्याम् नमः। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवि नमोऽस्तु ते करतलकरपृष्ठाभ्याम् नमः। ॐ खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापि नीबानभुषुण्ढी परिगायुधा हृदयाय नमः। ॐ शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्डास्वनेन नः पाहि चापज्यानिस्वनेन च शिरसे स्वाहा। ॐ प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरी शिखायै वषट्। ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् कवचायहुम्। ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वौषट्। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवि नमोऽस्तु ते अस्त्राय पठ। ध्यानम् विद्युद्दामसमप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटविलसद्धस्ताभिरासेविता हस्तैश्चक्रगदासिखेटविशिकांश्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्दिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम् खड्गम् चक्रगदेषु चापपरिघाम् चूलम् भुषुण्डीम् शिरः शङ्खम् सन्ददधीम् करैस्त्रिनयनाम् सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजौ हन्तुम् मधुम् कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुः कथ्यतेऽष्टमः निशामय तदुत्पत्तिम् विस्तराद्गततो मम।
महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेऽन्तरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धम् अधिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे तथा ततो मृगया व्याजेन हृतस्वाम्यस्य भूपतिः एकाकी हयमारुह्य जगामगहनम् वनम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरम् हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशम् यातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसाददनभोजनैः अणुवृत्तिम् ध्रुवम् तेऽद्य कुर्वन्त्यन्यमहीभृता असम्यग्व्यवशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्श सः सपृष्टस्तेन कस्त्वम् भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वम् दुर्मणा इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतम् वैश्य प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनाम् कुले पुत्रदारैर्निरस्तश्च धनलो बाधसाधुभिः विहीणश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहम् न वेद्मि पुत्राणाम् कुशला कुशलात्मिकाम् प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किम् नु तेषाम् गृहे क्षेमम् अक्षेमम् किम् नु साम्प्रतम् कथम् ते किम् नु सद्वृत्ता दुर्वृत्ताः किम् नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किम् भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम निष्ठुरताम् मनः यैः सन्त्यज्य पितृस्नेहम् धनलुब्धैर्निराकृतः पतिस्वजनहार्दम् च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते
यत् प्रेम प्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि किम् यन्न मनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्यासौ स च पार्थिव सत्तमः कृत्वा दुतौ यथा न्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवन् त्वामहम् प्रष्टुमिच्छाम्येकम् वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय तताम् विना मम त्वम् गदराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहम् च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवम् पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यम् किम् तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणामित्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम् तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् चावचञ्चुषु कनमोक्षार्हृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किम् न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामायाप्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पते महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन्ता हि सा देवी महामायेति याम् भवान् ब्रवीति कथमुत्पन्ना सा कर्मा स्याश्च किम् द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वम् श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदम् ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम देवानाम् कार्यसिद्ध्यर्थमाविर्भवति सा यदा
उत्पन्नेति तदा लोके सानित्याप्यभिधीयते। योगनिद्राम् यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः। तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ। सनाभिकमले विष्णोस्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् तुष्टावयोगनिद्राम् ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालया विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणी निद्राम् भगवतीम् विष्णोरतुलाम् तेजसः प्रभुः। ब्रह्मोवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वशक्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वम् देवि जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी। प्रकृतिस्त्वम् च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा। त्वम् श्रीस्त्वमीश्वरी त्वम् ह्रीस्त्वम् बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वम् शान्तिः क्षान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाणभुषुण्डी वरिघायुधा। सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परा पराणाम् परमा त्वमेव परमेश्वरी। यच्च किञ्चित् क्वचिद्वस्तु सतसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वम् किम् स्तूयसे तदा। यया त्वया जगत्स्रष्टा जगत्पात्यत्ययो जगत् सोऽपि निद्रावशम् नीतः कस्त्वाम् स्तोतुमिहेश्वरः। विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुम् शक्तिमान् भवेत्। सा त्वमित्थम् प्रभावैस्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ। प्रबोधम् च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच एवम् स्तुता तदा देवी तामसी तत्र वेदसा विष्णोप्रबोधनार्थाय निगन्तुम् मधुकैटभौ। नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः। उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः। एकार्णवेगि शयनात् ततः सददृशे शतौ मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमौ।
क्रोधरक्ते क्षणावत्त्वं ब्रह्मानं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोऽस्मत्तौ व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्यावुभावपि किमन्येण वरेणात्र एतावद्धि वृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तथा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गदितो भगवान् कमले क्षणः आवाम् जगिन यत्रोर्वे सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्य देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। ॐ मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गाबीजम् वायुस्तत्त्वम् यजुर्वेदस्वरूपम् श्रीमहालक्ष्मीप्रीत्यर्थम् मध्यमचरित्रजपे विनियोगः। ध्यानम् अक्षश्रक्परशृङ्गदेषु कुलिशम् पद्मम् धनुष्कुण्डिकाम् दण्डम् शक्तिमसिम् च चर्मजलजम् घण्डाम् सुराभाजनम् शूलम् पाशसुदर्शने च दधीम् हस्तैः प्रसन्नानना सेवे सैरिभमर्दिनीमिह महालक्ष्मीम् सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्णमब्दशतम् पुरा महिषे सुरानामधिपे देवानाम् च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवानिन्द्रो भोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तम् तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राज्ञनिलेन्दूनाम् यमस्य वरुणस्य च अन्येषाम् चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्वः कथितम् सर्वममरारिविचेष्टितम् शरणम् वः प्रपन्ना स्मो वधस्तस्य विचिन्त्यताम् इत्थम् निशम्य देवानाम् वचांसि मधुसूदनः चकारकोपम् शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः
निश्चक्राम महत्तेजो ब्रह्मणः शंकरस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तत भूनारी व्याप्तलोकत्रयं त्विषा यदभूच्छाम्भवं तेजस्तेन जायत तन्मुखम् याम्येन च भवन् केशा भागवो विष्णु तेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण च भवत् वारुणेन च जङ्घोरो निदम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्दा सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशिसमुद्भवाम् तां विलोक्यमुदं प्रापुरमरामगिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवान् चापं बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो गण्डामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बपतिर्ददौ प्रजापतिश्चाक्षपालां ददौ ब्रह्माकमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोधश्चामलं हारं मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केजूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्गजां मालां शिरस्युरसि च परा अददज्जलधिस्तस्यै पङ्कजं चाति शोभनम् हिमवान्वागनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै दत्तेजः पृथिवीमिमा अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोका समुद्राश्च च कम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधराः
जयेति देवाश्च मुदा तामोच सिंहवागिनी तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यममरारयः सन्नद्धाखिल सैन्यास्ते समुत्तस्तु रुधायुधाः आह किमेतदिति क्रोधादाभाष्य महिषासुरः अभ्यदावत तम् शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीम् व्याप्तलोकत्रयान्तिशा पादाक्रान्त्या नतभुवम् किरीटोन्निकिताम्बरा क्षोभिता शेषपातालाम् धनुर्ज्यानिस्वनेनता दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिता ततः प्रववृते युद्धम् तया देव्या सुरद्विषा शस्त्रास्तैर्बहुधा मुक्तैरादीपित दिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानाम् च सहस्रेण महागणुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुरः अयुतानाम् शतैः षड्भिर्बाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृतोरथानाम् कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानाम् च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्र युतशो रथनागहयैर्वृथाः युयुधः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तो रथानाम् दन्तिनाम् तथा हयानाम् च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुः शक्तिः केचित् पाशांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुदसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुताशनः निःश्वासान्मुमुचेजांश्च युध्यमाना रणेऽम्बिका त एव सद्यः सम्भूता गणा शतसहस्रशः युयुधुस्ते परशुभिर्बिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवे शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्कांस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्डास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुविशेरते
वेमुश्च केचिद्रुधिरं मुसलेन वृषं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तरा शरौघेन कृता केचिद्रणा जिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दणाः केषाञ्चिद्भागवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरर्व्याम् महासुराः एकबाक्षक्षिचरणा केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीत परमायुधाः नृतश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्न शिरसः खड्गशक्तिष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथ नागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असुराणाम् तथाम्बिका निन्ये क्षयम् यथा वह्निस्तृणदारुमहाचयम् स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् तुतुषुर्देवा पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः ध्यानम् उद्यद्भानुसहस्रकान्तिमरुणक्षौमाम् शिरोमालिकाम् रक्तालिप्तपयोधराम् जपवटीम् विद्यामभीतिम् वरम् हस्ताब्जैर्दधीम् त्रिनेत्रविलसद्वक्त्रारविन्दश्रियम् देवीम् बद्धहिमांशुरत्नमुकुटाम् वन्देरविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानम् तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ योद्धुमथाम्बिका स देवीम् शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य चित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारम् चैव वाजिना चिच्छेद च धनुः सद्यो ध्वजम् चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यदावतताम् देवीम् खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धणि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजम् प्राप्य पपाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः
चिक्षेप च ततस्तत्तो भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा ततापतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगमगजारूढश्चामरस्त्रिदशार्दणः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतम् हुङ्काराभिहतां भूमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धे न युयुधे तेनाच्छैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाने तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः कुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चान् चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णामहीतस्य व्यशीर्यत लाङ्गूलेनागतश्चाभ्यः प्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घणाः श्वासानिलास्ताः शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाद्मातमापतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वैपाशं तं बबन्ध महासुरम् तत्याजमागिषं रूपं सोऽपि बद्धो महामृदे ततः सिंहोऽभवत् सद्यो यावत्तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं चकर्ष जगर्ज च
कर्षसस्तु करं देवी खड्गेन निरकृन्तत। ततो महासुरो भूयो मागिशं वपुरा स्थितः। तथैव क्षोभयामास त्रैलोक्यं सचराचरम्। ततः क्रुद्धा जगन्माता चण्डिका पानमुत्तमम्। पपौ पुनः पुनश्चैव जहासारुणलोचना। ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः। विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिबूधरान्। स च तान् प्रहितांस्तेन चूर्णयन्ति शरोत्करैः। उवाच तं मदोद्धूतमुखरागाकुलाक्षरम्। देव्युवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम्। मया त्वयिह तेऽत्रैव गर्जिष्यन्त्याशु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरम्। पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः। अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः। तया महासिना देव्या शिरच्छित्स्वा निपातितः। ततो हाहा कृतं सर्वं दैत्यसैन्यं न नाशतत्। प्रकर्षं च परं जग्मुः सकला देवता गणाः। तुष्टुवस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः। जगुर्गन्धर्वपतयो नृदश्चाप्सरो गणाः। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। ध्यानम्। कालाभ्रभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखाम्। शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं। ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या। तां तुष्टवः प्रणति नम्रशिरोधरां सा वाग्भिः प्रकर्ष पुलकोद्गमचारुदेहाः। देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या। तामम्बिकामखिल देवमहर्षि पूज्याम् भक्त्या नतास्म विदधातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च। सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः। पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजनप्रभवस्य लज्जा। तां त्वां नतास्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत्। किं चातिवीर्यमसुरक्षयकारि भूरि।
किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्त जगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्ग्यजुषाम् निधानम् उद्गीथरम्यपदपाठवताम् च साम्ना देवी त्रयी भगवती भवभावनाय वात्ता च सर्वजगताम् परमार्त्रिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीः कैटभारि हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सकासममलम् परिपूर्णचन्द्रबिम्बानुकारिकणकोत्तमकान्तिकान्तम् अत्यद्भुतम् प्रकृतमात्तरुषा तथापि भक्त्रम् विलोक्य सकसा महिषासुरेण दृष्ट्वा तु देवि कुपितम् भ्रुकुटीकरालम् उद्यच्छशाङ्गसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतत् नीतम् बलम् सुविपुलम् महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषाम् तेषाम् यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यधारा येषाम् सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यद्यादृतः प्रतिदिनम् सुकृतीकरोति स्वर्गम् प्रयाति च ततो भवति प्रसादात् लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभाम् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता येभिर्हतैर्जगदुपैति सुखम् तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्यमधिगम्य दिवम् प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किम् न भवति प्रकरोति भस्म सर्वासुराणरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थम् मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिखरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननम् तव विलोकयताम् तदेतत् दुर्वृत्तवृत्तशमनम् तव देवि शीलम् रूपम् तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यम् च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दया त्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपम् च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा
त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलम् रिपुनाशनेन त्रातम् त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवम् रिपुगणाभयमप्यपास्तम् अस्माकमुन्मदसुरारि भवन्नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्डास्वनेन नः पाहि चापज्यानि स्वनेन च प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगताम् धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखे समस्तान् प्रणतान् सुरान् देव्युवाच व्रियताम् त्रिदशाः सर्वे यतस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्या कृतम् सर्वम् न किञ्चिदवशिष्यते यदयम् निहतः शत्रुरस्माकम् महिषासुरः यदि चापि वरो देयस्त्वयास्माकम् महेश्वरी संस्मृता संस्मृता त्वन्नो हिंसेच्छाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वाम् स्तोष्यत्यमलानने तस्य वित्तर्दिविभवैर्धनदारादिसम्पदा वृद्धये स्मत्प्रसन्ना त्वम् भवेच्छाः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितम् भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानाम् तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानाम् देवानामुपकारिणी तच्छृणुष्व मया ख्यातम् यथावत् कथयामि ते ह्रीं वो इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। अथ पञ्चमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजम् सूर्यस्तत्त्वम् सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम् घण्टाशूलहलानि शङ्खमुसले चक्रम् धनुः सायकम् हस्ताब्जैर्दधतीम् घनान्दविलसच्छीताम् सुतुल्यप्रभा गौरीदेहसमुद्भवाम् त्रिजगताम् आधारभूताम् महा
पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनी ओम क्लीम ऋषिरुवाच पुरा शुंभ निशुंभाभ्याम असुराभ्याम शचीपते त्रैलोक्यम यज्ञ भागाश्च हृता मदबलाश्रयात् तावेव सूर्यताम् तद्वदधिकारम् तथैन्दवम् कौबेरमथयाम्यम् च चक्राते वरुणस्य च तावेव पवनर्धिम् च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृदाधिकारास्त्रिदशास्ताभ्याम् सर्वे निराकृताः महासुराभ्याम् ताम् देवीम् संस्मरन्त्यपराजिताम् तयास्माकम् वरो दत्तो यथा पत्सु स्मृताखिलाः भवताम् नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिम् देवा हिमवन्तम् नगेश्वरम् जग्मुस्तत्र ततो देवीम् विष्णुमायाम् प्रतुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मताम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततम् नमः कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृताम् लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्या नृपनन्दना साब्रवीतान् सुरान् सुब्रूर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रम् ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तो कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोगरम् ददर्श चण्डामुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोगरा काप्यास्ते श्रीमहाराज भासयन्ति हिमाचलम् नैव तत्र क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ति दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे
ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंस संयुक्तम् एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिगानीतम् यदासीद्वेदसोद्भुतम् निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीम् ददौ चाभिर्मालामम्लान पङ्कजाम् छत्रम् ते वारुणम् गेः काञ्चनस्रावि तिष्ठति तथा यम् स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्दिदा नाम शक्तिरीशत्वया हृता पाशश्चलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससी एवम् दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेष कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवम् दूतम् देव्या महासुरम् इति चेति च वक्तव्या सागत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यम् त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी ताम् ततः प्राग श्लक्ष्णम् मधुरया गिरा दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन त्वत्सकाशमिहागतः अव्यागताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारिः स यदागशृणुष्व तत् मम त्रैलोक्यमखिलम् मम देवावशानुगाः यज्ञभागानकम् सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नम् च कृत्वा देवेन्द्रवाहनम् क्षीरोदमथ नोद्भूतम् अश्वरत्नम् ममामरैः उच्चैश्रवस संज्ञम् तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूताम् त्वाम् देवी लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वा ममानुजम् वापि निशुम्भमुर्विक्रमम् भज त्वम् चञ्चलापाङ्गी रत्नभूतासि वैयतः परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीराण्डस्मिता जगौ दुर्गा भगवती भद्रायजेदम् धार्यते जगत् देव्युवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किम् त्वत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो माम् जयति सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिपलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरा
माम् जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रता। त्रैलोक्येकः पुमान् तिष्ठेदग्रे शुम्भनि शुम्भयो अन्येषामपि दैत्यानां सर्वे देवान वैयुधि। तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका। इन्द्राद्याः सकला देवास्तस्तुर्येषां न संयुगे। शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखम्। सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः। केशाकर्षण निर्धूत गौरवाभागमिष्यसि। देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान्। किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। सत्त्वं गच्छ मयोक्तं ते यते तत्सर्वमादृतः। तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत्। ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूतसंवादो नाम पञ्चमोऽध्यायः। अथ षष्ठोऽध्यायः ध्यानम्। नागाधीश्वर विष्ठराम् पणिपणोत्तम् सोरुरत्नावली भास्वद्देहलताम् दिवाकरनिभाम् नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकराम् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वर भैरवाङ्कनिलयाम् पद्मावतीम् चिन्तये। ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतो मर्षपूरितः। समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुररात्ततः। सक्रोधप्राकदैत्यानामधिपम् धूम्रलोचनम्। हे धूम्रलोचनाशु त्वम् स्वसैन्यपरिवारितः। तामानय बलाद्दुष्टाम् केशाकर्षन विह्वलाम्। तत्परित्राणदः कश्चिद्यदि वोत्तिष्ठते परः। सहन्तव्योमरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रम् स दैत्यो धूम्रलोचनः। वृतः षष्ट्या सहस्राणामसुराणाम् द्रुतम् ययौ। स दृष्ट्वा ताम् ततो देवीम् तु हि नाचल संस्थिताम्। जगादोच्चैः प्रयाहीति मूलम् शुम्भनिशुम्भयोः। न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति। ततो बलान्नयाम्येष केशाकर्षण विह्वला। देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः। बलान्नयसि मामेवम् ततः किम् ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः। हुङ्कारेणैव तम् भस्म सा चकाराम्बिका ततः। अथ क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिका। ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः। ततो हृदसटः कोपात् कृत्वा नादम् सुभैरवम्। पपातासुरसेनायाम् सिंहो देव्या स्ववागणः। कांश्चित्करप्रहारेण दैत्यानास्येन चापरान्।
आक्रम्य चाधरे नान्यान् सजघान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरां स्वीकृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोऽपि न श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनम् बलं च क्षयितं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वाजति वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यता तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिका ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः ध्यानम्। ध्यायेयं रत्नपीठे शुककलपटितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि बालाम् ॐ। ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनमशीवर्णमभूत्तदा भ्रुकुटीकुटिलात्तस्या ललाटफलकाद्रुतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रकड्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्म परीदाना शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पाष्णिग्राहाङ्गुशग्राही योधगण्ढा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशणैश्चर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषु ग्रीवायामथ चापरम्
पादेनाक्रम्य चैवान्यमुरसान्यमपोषयते तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयच्चान्यानन्यांश्चाताडयत्तथा असिना निगता केचित् केचित् कड्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डोभिदुद्रवतां कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः चातयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बहुर्यथार्कबिम्बानि सुबहूनि घनोदरम् ततो जहासातिरुषा भीमं भैरवनादिनी काली करालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्साय च महासिंहं देवी चण्डमदावता गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भौमो सा खड्गाभिहतं मृषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टगासमिश्रमभ्येत्य चण्डिका मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवि भविष्यसि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः ध्यानम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम् ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीनचेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्त स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्या कालकेजास्तथा सुराः युद्धाय सज्जा निर्यान्तो आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः
आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृप घण्डास्वनेन तन्नादमम्बिका चोपबृंहयते धनुर्ज्या सिंहगण्डानाम् नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तम् निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषा भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनाम् तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाम्ययुः यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वदेवहि तच्छक्तिरसुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महागिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिगस्ता च मयूरवरवाहना योद्धुमव्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपम् या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीम् बिभ्रति तनुम् नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशम् वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रगस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशा नो देवशक्तिभिः हण्यन्तामसुरा शीघ्रम् मम प्रीत्याह चण्डिका ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चागधूम्रजटिलमीशा नम पराजिता दूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनिशुम्भयोः ब्रूहि शुम्भम् निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवाः सन्तहविर्भुजः योऽयम् प्रयात पातालम् यदि जीवितुमिच्छथ बलाबले पातत चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवाः पिशिते नवः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयम् शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिवृष्टिभिः ववर्षरुद्धतामर्षास्ताम् देवी ममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयाद्मात धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रोन्येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी
दैत्यान्दघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रे कुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्याम् रुधिरौघप्रवर्षिणः तुण्डप्रहार विध्वस्ता दंष्ट्राग्रक्षत वक्षसः वाराघमूर्त्या न्यपतन् चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टगासैरसुरा शिवदोत्यभिदूषिताः पेतुः पृथिव्याम् पतितांस्तांश्चकादाथ सा तदा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमो पतत्यस्य शरीरतः समुत्पतति मेदिन्याम् तत्र मानस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्ववज्रेण रक्तबीजमताडयते कुलिशेन हतस्याशु बहुशुश्रावशोनितम् समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समम् मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववागरक्तम् पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रे तमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्र बाणैर्महासुरैः शक्त्या जघान कौमारी वारागी च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मात्रेः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेन संशतशोऽसुराः तैश्चासुरा सृक्सम्भूतैरसुरैः सकलम् जगत् व्याप्तमासीत्ततो देव भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्रागसत्वरा उवाच कालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दोः प्रतीच्य त्वम् वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान्महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिका न चास्या वेदनाम् चक्रे गदा पातोऽल्पिकामपि तस्यागतस्य देहात्तु बहुशुश्रावशोनितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपातान्महासुराः तांश्चकादा च चामुण्डा पपौ तस्य च शोणितम्
देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघानरक्तबीजं तं चामुण्डा पीतशोणितम् सपपातमये पृष्ठे शस्त्रसङ्घसमागतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषाम् मातृगणो जातो ननर्ता शृङ्मदोद्धतः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्तबीजवधो नामाष्टमोऽध्यायः। अथ नवमोऽध्यायः ध्यानम्। बन्धूककाञ्चन निभम् रुचिराक्षमाला पाशाङ्कुशौ च वरदाम् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणम् त्रिनेत्रम् अर्धाम्बिकेशमनिशम् वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम् भोजश्चेच्छाम्यगम् श्रोतुम् रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्शमुद्वहन् अभ्यधावन्निशुम्भो च मुख्ययासुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुडाः क्रुद्धा हन्तुम् देवीमुपाययुः। आजगाममगावीर्यः शुम्भो विश्वमलैर्वृतः निगन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः। ततो युद्धमदीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोऽग्रम् मेघयोरिव वर्षतोः चिच्छेदांस्ताञ्छरांस्ताभ्याम् चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेशो शस्त्रौघैरसुरेश्वरौ निशुम्भनिशितम् खड्गम् चर्म चादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहम् देव्या वागणमुत्तमम् ताडिते वाहने देवे क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागता कोपाद्मातो निशुम्भोऽथ शूलम् जग्राह दानवः आयातम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदाम् सोऽपि चिक्षेपचण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्वत्वमागता ततः परशुगस्तन्तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमो निशुम्भे भीमविक्रमे भ्रातर्यतेव संक्रुद्धः प्रययौ हन्तुमम्बिका सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषम् बभौ नवः। तमायान्तम् समालोक्य देवी शङ्खमवादयत्
ज्याशब्दं चापि धनुषश्चकारातीव दुःसहम् पूरयामास ककुभो निजगण्डास्वनेन च समस्तदैत्यसैन्यानां तेजोवदविधायिना ततः सिंहो महानादैस्त्याजिदेभ महामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टगा समशिवं शिवदूते चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मंस्तिष्ठतिष्ठेति व्याजगाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो गोरोजितवानवनिपते शुम्भमुक्ताञ्चरान् देवी शुम्भस्तत्प्रगिताञ्चरान् चिच्छेदस्वशरैरुग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतम् सतताभिहतो भूमो मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतना मात्रकार्मुका आजघानशरैर्देवीम् कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूनामयुतम् धनुजेश्वरः चक्रायुधेन दिदिजश्छादयामास चण्डिका ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिका अभ्यदावद वैहन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाम् चिच्छेत चण्डिका खड्गेन शितधारेण स च शूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निसृतोऽपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रगस्य स्ववनत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्रम् दंष्ट्रा क्षुण्ण शिरोधरान् असुरांस्तांस्तथा काली शिवदूते तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोजेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाकृताः वज्रेण चैन्द्रियहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूते मृगाधिपैः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः ध्यानम्। उत्तप्त हेमरुचिराम् रविचन्द्रवह्निनेत्रा
धनुःशरयुताङ्कुशपाशशूलम् रम्यैर्भुजैश्च दधीम् शिवशक्तिरूपा कामेश्वरीम् हृदि भजामि दृदेन्दुलेखा ॐ ऋषिरुवाच निशुम्भम् निगतम् दृष्ट्वा भ्रातरम् प्राणसम्मितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपाद्दुष्टे त्वम् मा दुर्गे गर्वमावह अन्यासाम् बलमाश्रित्य युध्यसे याति मानिनि देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका देव्युवाच अहम् विभूत्या बहुभिरिगरूपैर्यदा स्थिता तत्संहृतम् मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धम् देव्या शुम्भस्य चोभयोः पश्यताम् सर्वदेवानामसुराणाम् च दारुणम् शरवर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो बुमुचेयान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिता ततः खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यदावत्तदा देवीम् दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गम् चिच्छेद चण्डिका धनुर्मुक्तैश्चितैर्बाणैश्चर्म चार्ककरामलम् हताश्वः स तदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरम् घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरम् निशितैः शरैः तथापि सोऽभ्यतावत्ता मुष्टिमुद्यम्य वेगवान् समुष्टिम् पातयामास हृदये दैत्यपुङ्गवः देव्यास्तम् चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीम् गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धम् खेतदा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमम् सिद्धमुनिविस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यदावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि
सगदा सुपपातोर्व्याम् देवी शूलाग्र विक्षतः चालयन् सकलाम् पृथ्वीम् साध्विद्वीपाम् सपर्वताम् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलम् च भवन्नभः उत्पातमेघाः सोल्काये प्रागा संस्ते शमम् ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितम् जगुः अवादयंस्तथैवान्ये नृदश्चाप्सरोगणाः वहुः पुण्यास्तथा वाता सुप्रभो भूद्दिवाकरः जज्ज्वलुश्चाग्नयः शान्ता शान्ता दिग्जनितस्वनाः ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम दशमोऽध्यायः। अथ एकादशोऽध्यायः ध्यानम्। बालरविद्युतिमिन्दुकिरीटाम् तुङ्गकुचाम् नयनत्रययुक्ताम् स्मेरमुखीम् वरदाङ्कुशपाशाभीतिकराम् प्रभजे भुवनेशीम्। ओ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्ताम् कात्याजिनीम् तुष्टुवुरिष्टलाभात् विकाशिवक्त्राब्ज विकाशिताशाः देवि प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृष्णमलङ्घवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानाम् शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणी कौशाम्बहक्षरिके देवी नारायणि नमोऽस्तु ते त्रिशूलचन्द्रायिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे नघे
कौमारी रूप संस्थाने नारायणि नमोस्तुते। शङ्खचक्र गदा शार्ङ्ग गृहीत परमायुधे प्रसीत वैष्णवी रूपे नारायणि नमोस्तुते। गृहीतोऽग्र महाचक्रे दंष्ट्रो धृत वसुन्धरे वराहरूपिणि शिवे नारायणि नमोस्तुते। नृसिंहरूपेणोऽग्रेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते। किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रे नारायणि नमोऽस्तुते। शिवदूतेस्वरूपेण हत दैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते। दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रिर्महाविद्ये नारायणि नमोऽस्तुते। मेधे सरस्वतिवरे भूतिभाब्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्रागिनो देवी दुर्गे देवि नमोऽस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते। ज्वालाकरालमत्युग्रमशेषासुरसूदनम् त्रिशूलम् पातु नोर्भीतेर्भद्रकालि नमोऽस्तुते। हिनस्थितैत्यतेजांसि स्वनेनापूर्यया जगते सा गण्डा पातु नो देवी पापेभ्यो नः सुतानिव असुरासृग्वसा पङ्कचच्छितस्ते करोज्ज्वलः। शुभाय खड्गो भवतो चण्डिके त्वां नता वयम् रोगानशेषानपहंसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रिता ह्याश्रयतां प्रयान्ति। एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवि महासुराणाम् रूपैरनेकैर्बहुधात्ममूर्तिम् कृत्वाम्बिके तत्प्रकरोति कान्या। विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च का त्वदन्या। मम त्वगर्देति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेश वन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः। देवि प्रसीद परिपालय नोरिभीतेः नित्यं यथासुरवदा दधुनैव सद्यः। पापाणि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणी त्रैलोक्यवासिनामेद्ये लोकानां वरदा भव। देव्युवाच वरदागं सुरगणा वरं यन्मनसेच्छत तं वृणध्वं प्रयच्छामि जगतामुपकारकम्। देवावूचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भ निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ। नन्दगोपगृहे जाता यशोदा गर्भसम्भवा
ततस्तौ नाशयिष्यामि विन्ध्याचल निवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्यह निश्यामि वै प्रचित्तांस्तु दानवान् भक्षयन्त्याश्च दानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमे कुसुमोपमाः ततो माम् देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततम् रक्तदन्तिका भूयश्च शतवार्षिक्य मनावृष्ट्या मनम्भसि मुनिभिः संस्तुत भूमो सम्भविष्याम्ययोनिज ततः शतेन नेत्राणाम् निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति माम् ततः ततोऽहमखिलम् लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टेः प्राणधारकैः शाकम्भरीति विख्यातिम् तदा यास्याम्यहम् भुवि तत्रैव च वदिष्यामि दुर्गमाख्यम् महासुरम् दुर्गादेवीति विख्यातम् तन्मे नाम भविष्यति पुनश्चाहम् यदा भीमम् रूपम् कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनाम् त्राणकारणात् तदा माम् मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातम् तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधाम् करिष्यति तदाहम् ब्राह्मरम् रूपम् कृत्वा सङ्ख्याय षट्पदम् त्रैलोक्यस्य गिदार्थाय वदिष्यामि महासुरम् ब्राह्मरीति च माम् लोकास्तदा स्तोष्यन्ति सर्वतः इत्थम् यदा यदा बाधा दानवोत्सा भविष्यति तदा तदावतीर्याहम् करिष्याम्यदि संक्षयम् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये देव्यास्तुतिर्नाम एकादशोऽध्यायः। अथ द्वादशोऽध्यायः ध्यानम्। विद्युद्दामसमप्रभाम् मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटविलसद्दस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिकाम् चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे। ॐ देवी उवाच एभिस्तवैश्च माम् नित्यम् स्तोष्यते यः समागितः तस्याहम् सकलाम् बाधाम् नाशयिष्याम्यसंशयम् मधुकैडभनाशम् च मगिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वधम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषाम् दुष्कृतम् किञ्चित् दुष्कृतोत्था न चापदः भविष्यति न दारिद्र्यम् न चैवेष्टवियोजनम् शत्रुतो न भयम् तस्य दस्युतो वा न राजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च सदा भक्त्या परम् स्वस्तयनम् हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम
यत्रैतत्पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वम् ममैतच्चरितम् उच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजाम् तथा कृता प्रतीक्षिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैतन्माहात्म्यम् श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यम् तथा चोत्पत्तयः शुभाः पराक्रमम् च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयम् यान्ति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् मागात्म्यम् मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यम् शृणुयान्मम उपसर्गाः शमम् यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नम् च नृभिर्दृष्टम् सुस्वप्नमुपजायते बालग्रहाभिभूतानाम् बालानाम् शान्तिकारकम् सङ्घातभेदे च नृणाम् मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणाम् बलहानिकरम् परम् रक्षोभूतपिशाचानाम् पठनादेव नाशनम् सर्वम् ममैतन्माहात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत् सुचरिते श्रुते श्रुतम् हरति पापानि तथारोग्यम् प्रयच्छति रक्षाम् करोति भूतेभ्यो जन्मनाम् कीर्तनम् मम युद्धेषु चरितम् यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतम् भयम् पुंसाम् न जायते युष्माभिस्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभाम् मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा बातेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे मृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितम् नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितम् मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानाम् तत्रैवान्तरधीयत
तेऽपि देवानिरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनी तस्मिन्महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवम् भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वम् सैव विश्वम् प्रसूयते सा याचिता च विज्ञानम् तुष्टा ऋद्धिम् प्रयच्छति व्याप्तम् तयैतत्सकलम् ब्रह्माण्डम् मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकालेन्द्रणाम् सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तम् पुत्रांश्च मतिम् धर्मे गतिम् शुभा ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये फलस्तुतिर्नाम द्वादशोऽध्यायः। अथ त्रयोदशोऽध्यायः ध्यानम् बालार्कमण्डलाभासाम् चतुर्बाहुम् त्रिलोचनाम् पाशाङ्कुशवराभीतेर्धारयन्तीम् शिवाम् भजे। ॐ ऋषिरुवाच एतत्ते कथितम् भूप देवी माहात्म्यमुत्तमम् एवम् प्रभावा सा देवी ययेदम् धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणम् परमेश्वरी आराधिता सैव नृणाम् भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागम् तम् ऋषिम् संशितव्रतम् निर्विण्णोति ममत्वेन राज्यापहरणेन च जगामसद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदी पुलिन संस्थितः स च वैश्यस्तपस्तेऽपे देवी सूक्तम् परम् जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिम् महीमयी अर्हणाम् चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यथाहारौ तन्मनस्कौ समाहितौ ददुस्तौ बलिम् चैव निजगात्रा श्रिगुक्षितम् एवम् समाराधयतोऽस्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षम् प्राह चण्डिका
देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रे नृपो राज्यम् अविभ्रंश्यन्यजन्मनि अत्रैव च निजम् राज्यम् हतशत्रुबलम् बलात् सोऽपि वैश्यस्ततो ज्ञानम् वव्रे निर्विण्णमानसः ममेत्यगमिति प्राज्ञः सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वम् राज्यम् प्राप्स्यते भवान् हत्वा रिपूनस्खलितम् तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्म देवाद्विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तम् प्रयच्छामि संसिद्ध्यै तव ज्ञानम् भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितम् वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवम् देव्या वरम् लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्निर्भविता मनुः एवम् देव्या वरम् लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्निर्भविता मनुः क्लीं वोम् इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सुरथवैश्ययोर्वरप्रदानम् नाम त्रयोदशोऽध्यायः ॐ खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापि निबाणभुषुण्डी बरिगायुधा हृदयाय नमः ॐ शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च शिरसे स्वाहा ॐ प्राच्याम् रक्ष प्रतीच्याम् च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्याम् तथेश्वरी शिखायै वषट् ॐ सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् कवचायहुम् ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वौषट् ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राय नो देवी दुर्गे देवि नमोऽस्तु ते अस्त्राय पठ ध्यानम् विद्युद्दामसमप्रभा मृगपतिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवालखेटविलसद्धस्ताभिरासेविताम् हस्तैश्चक्रगदासिखेटविशिकाञ्चापम् गुणम् तर्जनीम् बिभ्राणामनलात्मिकाम् शशिधराम् दुर्गाम् त्रिनेत्राम् भजे ऋग्वेदोक्तम् देवी सूक्तम् अहमित्यष्टर्चस्य सूक्तस्य वागाम्भृणीर्षिः
सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाया रुचो जगति शिष्टानां तृष्टुच्छन्दः देवी माहात्म्यपाठे विनियोगः ध्यातम् सिंहस्ता शशिशेखर मरकत प्रक्यैश्चतुर्भिर्भुजैः शंखं चक्रधनुःशरांश्च दधि नेत्रैस्त्रिभिः शोभिता आमुक्ताङ्गदहार कङ्कणरणत्काञ्चीरणन्नूपुरा दुर्गा दुर्गति हारिणी भवतु नो रत्नोल्लसत्कुण्डला ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः अहं मित्रावरु नोभा बिभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहं सोममाघनसं बिभर्म्यहं त्वष्टारमुत पूषणं भगम् अहं ददामि द्रवीणं हविष्माते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री संगमानि वसूनां चिकिदुषी प्रथमा यज्ञियानां तां मा देवा व्याददुः पोरुत्रा भूरिस्तात्रा भूया अवेशयन्तीम् मया सो अन्नमत्ति यो विपश्यति यः प्राणीति ययीं शृणोत्युक्तम् अमन्तवो मां त उपक्षीयन्ति श्रुधि श्रुतश्रद्धिवन्ते वदामि अहमेव स्वजमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्मानं तमृषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विशेषरवेहं तवावो अहं जनाय समदं कृणोम्यहं द्यावा पृथिवी आविवेश अहं सुवे पितरमस्य मूर्धं मम योनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वोतामून्द्यां वष्मनोपस्पृशामि अहमेव वात इव प्रवाभ्यारभमाना भुवनानि विश्वा परो दिवा पर एन पृथिव्यै तावति महिना संबभूव अथ प्राधानिकं रहस्यम् ॐ अस्य श्री सप्तशतीरगस्य त्रयस्य नारायण ऋषिः अनुष्ठुप् छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवताः यथोक्तफलावाप्त्यर्थं जपे विनियोगः राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यं यन्मया देव्या स्वरूपं येन च द्विज विधिना ब्रूहि सकलं यथावत्प्रणतस्य मे ऋषिरुवाच इदं रहस्यं परमं अनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तव वाच्यं नराधिपा सर्वस्याद्या महालक्ष्मेस्त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता मातुलुङ्गं गदां खेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभार परमं रूपं तमसा केवलेन हि
साभिन्नाञ्जन सङ्काशादंष्ट्राङ्गितवरानना विशालोचना नारी बभूवतनु मध्यमा खड्गपात्र शिरःखेटैरलङ्कृत चतुर्भुजा कबन्धहारं शिरसा बिभ्रानाहि शिरःस्रजम् सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा नाम कर्म च मे मातर्देहि तुभ्यं नमो नमः तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमाम् ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारीक्षुधातृशा निद्रातृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योधीते सोऽश्नुते सुखम् तामित्युक्त्वा महालक्ष्मी स्वरूपमपरं नृप सत्त्वाक्येनातिशुद्धेन गुणेनेन्दुप्रभं ददौ अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ महाविद्या महावाणी भारती वाक् सरस्वती आर्या ब्राह्मी कामधेनुर्वेद गर्भा च धीश्वरी अथो वाच महालक्ष्मीर्महाकालीं सरस्वती युवां जनयतां देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनं स्वयम् हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मण् विधे विरिञ्चेति धातरित्याहतं नरम् श्रीः पद्मे कमले लक्ष्मीत्याह माता च तां स्त्रियम् महाकाली भारती च मिथुने सृजतः सः एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरम् जनयामास पुरुषं महाकाली सितां स्त्रियम् सरुद्रः शङ्करस्तानुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः शास्त्री भाषाक्षरास्वरा सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नी महालक्ष्मीर्नृपत्रयी रुद्राय गौरीं वरदां वासुदेवाय च श्रियम् स्वरया सह सम्भूय विरिञ्जोऽण्डमजीजनत् बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रदानादि कार्यजातमभूनृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमम् पुपोषपालयामास तल्लक्ष्म्या सह केशवः सञ्जहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्त्वमयीश्वरी निराकारा च साकारा सैव नानाभिधानभृत् नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित् ॐ
इति प्राधानिकं रहस्यं सम्पूर्णम्। अथ वैकृतिकं रहस्यं ऋषिरुवाच त्रिगुणातामसी देवी सात्विकी या त्रिधोदिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते योगनिद्रा हरे रुक्ता महाकाली तमो गुणा मधुकैडभनाशार्थं यां तुष्टा वामुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशनदंष्ट्रासा भीमरूपापि भूमिपा रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियः खड्गबाणगदाशूलचक्रशङ्खभुषण्डिभृते परिघं कार्मुकं शीर्षं निश्चोदद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशी कुर्यात् पूजा कर्तुश्चराचरम् सर्वदेव शरीरेभ्यो याविर्भूतामित प्रभा त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला रक्तमद्या रक्तपादा नीलजङ्घोरुरुन्मदा सुचित्रजगना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणादः करक्रमात् अक्षमाला च कमलं बाणोऽसिः कुलिशं गदा चक्रं त्रिशूलं परशुः शङ्खो गण्डा च पाशकः शक्तिर्दण्डश्चर्म चापं पानपात्रं कमण्डलुः अलङ्कृतभुजा मेभिरायुधैः कमलासना सर्वदेवमयी मीशां महालक्ष्मीमिमां नृपा पूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत् गौरीदेहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हणी दधौ चाष्टभुजा बाणमुसले शूलचक्रभृते शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिपा एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमचिनी देवी शुम्भासुरनिबर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः पृथगासां निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयम् विरिञ्चिस्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्यादशानना दक्षिणेष्टभुजा लक्ष्मीर्महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिपा दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यो च सम्पूज्यौ सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी
नवास्याशक्तयः पूज्यास्तदा रुद्रविनायकौ नमो देव्याय इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजये जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारैः गन्धपुष्पैस्तथाक्षतैः धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृपा बलिमांसादिपूजेयम् विप्रवर्ज्यामयेरिता तेषाम् किल सुरा मांसैर्नोक्ता पूजा नृप क्वचित् प्रणामा च मनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागे ग्रतो देव्याश्चिन्नशीर्षम् महासुरम् पूजयेन्मगिषम् येन प्राप्तम् सायुज्यमीशया दक्षिणे पुरतः सिंहम् समग्रम् धर्ममीश्वरम् वाहनम् पूजयेद्देव्या धृतम् येन चराचरम् कुर्याच्च स्तवनम् धीमान् तस्या एकाग्रमानसः ततः कृताञ्जलिर्भूत्वा स्तुवीतचरितैरिमैः एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्धम् तु न जपेज्जपम् छिद्रमवाप्नुयात् प्रदक्षिण नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापये जगद्धात्रे मुहुर्मुहुरदन्त्रितः प्रतिश्लोकम् च जुहुयात् पायसम् तिलसर्पिषा जुहुयात् स्तोत्रमन्त्रैर्वा चण्डिकायै शुभम् हविः भूयो नाम पदैर्देवीम् पूजयेत् सुसमाहितः प्रयतः प्राञ्जलिः प्रह्वः प्रणम्यारोप्य चात्मनि सुचिरम् भावयेदीशाम् चण्डिकाम् तन्मयो भवेत् एवम् यः पूजयेद्भक्त्या प्रत्यहम् परमेश्वरीम् भुक्त्वा भोगान्यथा कामम् देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यम् चण्डिकाम् भक्तवत्सलाम् भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरी यथोक्तेन विधानेन चण्डिकाम् सुखमाप्स्यसि इति वैकृतिकम् रहस्यम् सम्पूर्णम्। अथ मूर्तिरहस्यम्। ऋषिरुवाच नन्दा भगवती नाम या भविष्यति नन्दजा स्तुता सा पूजिता भक्त्या वशी कुर्याज्जगत्त्रयम् कनकोत्तमकान्तिः सा सुकान्ति कनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जैरलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्या स्वरूपम् वक्ष्यामि शृणु सर्वभयापहम्
रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पतिं नारीवानुरक्ता देवी भक्तं भजेज्जनम् वसुदेव विशाला सा सुमेरुयुगलस्तनी दीर्घौ लम्बावति स्थूलौ तावतीव मनोहरौ कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधी भक्तान् सम्पाययेद्देवी सर्वकामदुघौ स्तनौ खड्गम् पात्रम् च मुसलम् लाङ्गलम् च बिभर्दिसा आख्याता रक्तचामुण्डा देवी योगेश्वरीति च अनया व्याप्तमखिलम् जगत्स्थावरजङ्गमम् इमाम् यः पूजयेद्भक्त्या स व्याप्नोति चराचरम् भुक्त्वा भोगान्यथा कामम् देवी सायुज्यमाप्नुयात् अधीतेज इमम् नित्यम् रक्तदन्त्या वपुस्तवम् तम् सा परिचरेद्देवी पतिम् प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरणाभिस्त्रिवली विभूषिततनूदरी सुकर्कषसमोत्तुङ्गवृत्तपीनघनस्तनी मुष्टिम् शिलीमुखा पूर्णम् कमलम् कमलालया पुष्पपल्लवमूलादिफलाढ्यम् शाकसञ्चयम् काम्यानन्तरसैर्युक्तम् क्षुत्रन्मृत्युभयावहम् कार्मुकम् च स्फुरत्कान्ते बिभ्रते परमेश्वरी शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता विशोकादुष्टदमने शमने दुरितापदा उमा गौरी सती चण्डी कालिका सा च पार्वती शाकम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन् नमन् अक्षय्यमश्नुते शीघ्रम् अन्नपानामृतम् फलम् भीमापि नीलवर्णा सा दंष्ट्रा दशनभासुरा विशालोचना नारी वृत्तपीनपयोधरा चन्द्रहासम् च डमरुम् शिरः पात्रम् च बिभ्रति एकवीरा कालरात्रिः सैवोक्ता कामदा स्तुता तेजोमण्डल दुर्दर्शा भ्रामरी चित्रकान्तिभृत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरपाणिः सा महामारीति गीयते इत्येता मूर्तयो देव्या या ख्याता वसुधाधिपा जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः इदम् रहस्यम् परमम् न वाच्यम् कस्यचित् त्वया व्याख्यानम् दिव्यमूर्तेनामभीष्टफलदायकम् तस्मात् सर्वप्रयत्नेन देवीम् जप निरन्तरम् सप्तजन्मार्जितैर्घोरैर्ब्रह्महत्या समैरपि पाठमात्रेण मन्त्राणाम् मुच्यते सर्वकिल्बिषैः देव्या ध्यानम् मया ख्यातम् गुह्याद्गुह्यतरम् महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्यास्त्वम् प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवी सर्वम् देवीमयम् जगत् अतोऽहम् विश्वरूपाम् ताम् नमामि परमेश्वरी इति मूर्तिरहस्यम् सम्पूर्णम्।
क्षमा प्रार्थना अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी आवाहनं न जानामि न जानामि विसर्जनम् पूजां चैव न जानामि क्षम्यतां परमेश्वरी मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे अपराधशतं कृत्वा जगदम्बेदि चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु अज्ञानाद्विस्मृतेर्भ्रान्त्या यन्योनमधिकं कृतम् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरि जगन्मातः सच्चिदानन्द विग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी गुह्यादिगुह्य गोप्त्रे त्वं गृहाणास्मत्कृतं जपम् सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी श्रीजगदम्बार्पणमस्तु।